नमस्कारः। वचस्तत्र प्रयोक्तव्यं यत्रोक्तं लभते फलम्। स्थायी भवति चात्यन्तं रागः शुक्लपटे यथा। प्राज्ञदर्शकानां समक्षम् अस्मदीय बालवचांसि सर्वथा फलितानि भवन्ति इति आहितविश्वासाः वयं वार्तावल्याः नूतनमेकमङ्कमादाय पुनरुपस्थिताः अत्र। गवीशोऽहम् अभिवादये सर्वान्। वार्तावल्याश्च आरम्भात् आरभ्य अधुनावधि अस्याः शुभ्रधवले पटे भवतां प्रियदर्शकानाम् अनुरागस्य रमणीयो रागः गहनताम् आदाय स्थायीभूतः इव लक्ष्यते। तस्माच्चैव विनालस्यं प्रत्येकम् अङ्कं मोहकरूपेण प्रस्तोतुम् उद्यमरताः सन्ति वार्तावली सदस्याः। नूनं सूक्तिबोधः अयं प्रेरणाभूतोऽस्ति अस्मत्कृते। आलस्यं हि मनुष्याणां शरीरस्थो महान् रिपुः नास्ति उद्यमसमो बन्धुः कृत्वायं नावसीदति। आलस्य मनुष्य के शरीर के भीतर ही रहने वाला बलशाली शत्रु है। परिश्रम जैसा अन्य कोई भी स्वजन नहीं है जिसे करके कभी खिन्न नहीं होना पड़ता। Slothfulness is the worst enemy of humankind that resides within, while there is no friend better than hard work, which never lets despair set in. ज्योतिः नूनम् अयमेव बोधः उद्बोधयति अहर्निशं वार्तापरिज्ञानाय तत् संसूचनाय च कृतश्रमान् आस्माकीन वार्ताहरान् तेषां चैव इमे प्रयासाः प्रवहन्ति अत्र प्रवाहि वार्तासु। प्रधानमंत्री नरेंद्र मोदी स्वीडन ब्रिटेन जर्मनी देशानां यात्रां सम्पाद्य स्वदेशं प्रत्यागतः। प्रधानमन्त्रिणा नरेंद्र मोदिना लंदनस्थे वेस्टमिन्स्टर भवने भारत की बात सबके साथ इति कार्यक्रमे भारतीय समुदाय समक्षं स्वीय विचारान् प्रस्तुवता प्रोक्तं यत् आतङ्कवादम् अभिलक्ष्य भारतं न कथमपि पराभविष्यति। तेनोक्तं यत् सर्जिकल स्ट्राइक इति लक्ष्यकेन्द्रित आक्रमणं किल प्रतिवेशि देशमूलाय आतङ्कवाद सृजनकेन्द्राय भारतस्य प्रबल प्रत्युत्तरमासीत्। प्रधानमन्त्रिणा प्रोक्तं यत् कयाचिदपि बालिकया सह विधीयमानः अत्याचारः नैव सहिष्यते, विषये चास्मिन् राजनीतिः नैव आचरणीया। लंदने प्रधानमन्त्रिणा नरेंद्र मोदिना ब्रिटिश प्रधानमन्त्रिणा थेरेसा मे वर्यया सह द्विपक्षीय मन्त्रणा विहिता। उभाभ्यामपि नेतृभ्यां सम्भूय कार्याचरण संकल्पः उदीरितः। प्रधानमन्त्रिणा श्रीमोदिना निजयात्रावधौ लंदने अल्बर्ट एम्बैंकमेंट गार्डन इत्यस्मिन् उद्याने श्रेष्ठ महात्मनः बसवेश्वरस्य प्रतिमायां पुष्पाञ्जलिरर्पितः। प्रधानमन्त्री लंदने राष्ट्रमण्डल शिखर सम्मेलने जलवायु परिवर्तन लघुद्वीपीय देशानां च विकास सम्बद्धान् विषयान् उपस्थापयत्। कांग्रेस सहितैः सप्तदलैः देशस्य प्रधान न्यायाधीशं विरुध्य महाभियोग प्रस्तावः राज्यसभायाः सभापतये समर्पितः। वित्तमन्त्री अरुण जेटली प्रत्यपादयत् यत् महाभियोगास्त्रम् उपयुज्य कांग्रेसदलं न्यायाधीशान् भयातङ्कितान् विधातुं प्रयतते। राष्ट्रपतिः रामनाथ कोविन्दः अद्य 11 वादने श्री लालबहादुर शास्त्री राष्ट्रिय संस्कृत विद्यापीठस्य 17 दीक्षान्त समारोहे सहभागी अभवत्। तत्र तेन विविध छात्रेभ्यः उपाधयः उपायनीकृताः। भारतीय वायुसेनया ऐषमः गगनशक्तिः इति सैन्याभ्यासावधौ हिन्द महारणवक्षेत्रे स्वकीय युद्धकक्षमताः प्रदर्शिताः। अस्मिन् अभ्यासे सुखोई 63 श्रेणिकैः विमानैः वायुसेनायाः पूर्वतटवर्ति वायुसैन्यस्थात्रात् उड्डयनं विधाय लक्ष्याणि सम्यक् भेदितानि। उत्तर कोरिया देशेन सर्वविधानि पारमाण्विक प्रक्षेपस्य परीक्षणानि निरस्तुम् उद्घोषितम्। दक्षिण कोरिया देशेन सह उत्तर कोरिया देशस्य महत्वपूर्ण मन्त्रणातः प्राक् उत्तर कोरिया नेता किम जोंग उनः एतत् उद्घोषितवान्। जापान अमेरिकाभ्यां निर्णयोऽयम् अभिनन्दितः। ऑस्ट्रेलिया देशे गोल्ड कोस्ट नगरे 21 राष्ट्रमण्डल क्रीडा स्पर्धानां समाप्तिरभूत्। भारतेन आयोजनेऽस्मिन् 26 स्वर्णपदकानि, 20 रजतपदकानि, 20 कांस्यपदकानि समेत्य 66 पदकानि समधिगतानि। गवीश प्रवाहि वार्तासु संस्कृतभाषायाः धारासारप्रवाहम् अधिकृत्य चिन्तयामि यत् पुरातनी सति अपि भाषा इयम् अधुनातनेऽपि काले लोकानां चित्तहारिणी सिद्ध्यति। आम्, संस्कृतस्य च अस्यै अनुपमतायै हेतुभूताः सन्ति अस्याः भाषायाः अभिवृद्धये प्राणपणेन प्रयासरताः संस्कृतविद्वांसः।
तत्र च पाश्चात्य संस्कृत विदुषां संस्कृत विषयकान् तथोक्तान् अधिक्षेपान् पूर्वपक्ष सिद्धांत पक्ष विधिना विखंड्य विदेशेषु अपि संस्कृत ध्वजम् उत्तुंगम् उत्तोलयन् विराजते श्रीमान राजीवः मल्होत्रा। राजीवः मल्होत्रा अस्ति अयं तादृशो जनः येन संस्कृतं तदाधृतं भारतीय इतिहास प्रख्यापनपरं प्रायः असङ्गतं प्रतीपतः विधीयमानं व्याख्यानादिकं विदलय्य अथ पूर्वाग्रही पाश्चात्य विचार पृष्ठपङ्के साग्रहं पौर्वात्यसुरभिसमन्वितम् आत्मानम् आविर्भूय स्वीयं राजीवनाम विद्यते निःसंशयम् अन्वर्थीकृतम्। केन नु संस्कृतानुरोधिना तद्विरोधिना वा न ज्ञायेरन् राजीवरचितानि बीइंग डिफरेंट, ब्रेकिंग इंडिया, द बैटल फॉर संस्कृत सदृशानि सर्वतः प्रथितिपथ प्राप्तानि पुस्तकानि। तेन तु स्वीयायासमात्रेणैव विरोधिमतमतान्तरं भृशं समालोच्य ब्रिटिश पार्लियामेंट भारतीय मंचादिषु विविध सम्मानं समर्ज्य अद्यावधि कथमिव उन्नीतम् उन्नीयमानं च विद्यते संस्कृतम् इति चर्चास्पदत्वं भजमानः अयमिह राजीव मल्होत्रा सहकृतः विशिष्टः संवादः। वस्तुतः भवांस्तु पूर्वतः अभियान्त्रिकी विशेषज्ञः, कुशलोद्यमी अथ मीडियादि विशिष्टसेवा क्षेत्राणाम् अनुभवी अपि वर्तते। परं ततः संस्कृतं प्रति भवदीया रुचिः कथं वृद्धा? ततश्च द बैटल फॉर संस्कृत, बीइंग डिफरेंट, ब्रेकिंग इंडिया, इंद्राज नेट इत्येतादृशानि पुस्तकानि भवता कथं प्रणीतानि? भारतीय संस्कृति के दो कुरुक्षेत्र हैं। एक तो कुरुक्षेत्र है अंदर ही, आपस में ही लड़ाई हो रही लोगों की। एक और कुरुक्षेत्र है विदेश में, विराट कुरुक्षेत्र, जिसको ग्लोबल डिस्कोर्स कह सकते हैं। उसमें हमारी जो संस्कृति है उसको मिस रिप्रेजेंट किया जा रहा है, ट्रांसलेशन गलत की जा रही है और उसके अगेंस्ट काफ़ी कुछ लिखा जा रहा है। तो ह्यूमन राइट्स के बारे में लिखा जा रहा है कि ये जो संस्कृति है ख़राब है। तो ये जो दूसरी वाली संस्कृति की कुरुक्षेत्र है, जो ग्लोबल डिस्कोर्स है, हम उसमें काम कर रहे हैं। तो उसमें काम करने के लिए पहले तो हमको दूसरों के बारे में पूर्व पक्ष करना है कि वो लोग कौन हैं, क्या उनका इतिहास है, क्या फ़िलॉसफी है, क्या पॉलिटिकल थॉट है, क्या उनका एजेंडा है, और उसके अनुसार उनको पहचानना है। तो वो समझने के बाद फिर हमारे शास्त्र क्या लिखते हैं, हमारी आइडियोलॉजी क्या है, हमारे विचार क्या है हमारी संस्कृति के साथ, इन दोनों को समझने के बाद हम उनको जवाब दे सकते हैं। पहले पूर्व पक्ष फिर उत्तर पक्ष। ये लेकिन जब जवाब देते हैं, हम जवाब सिर्फ पेन ये कीबोर्ड से नहीं देते, हम सामना करके देते हैं। हम उनके पास जाकर उनसे बातचीत करते हैं, उनको चैलेंज करते हैं। और इसी के कारण 5-10 वर्ष ऐसे काम करने के बाद फिर एक पुस्तक निकलती है। सो माई वर्क इज़ एनकाउंटरिंग विद द इंग्लिश स्पीकिंग वर्ल्ड, रिप्रेजेंटिंग आवर संस्कृति इन ए पॉजिटिव वे, इन ए वेरी नाइस वे, ऑथेंटिक वे। बीइंग डिफरेंट अर्थात वैभिन्यं विभिन्नता वा इत्याख्यस्य भवदीय प्रथितपुस्तकस्य कस्मिंश्चित् अध्याये भवता 8,100 तादृशाः भारतीयाः सांस्कृताः वा शब्दाः संकलय्य उपन्यस्ताः वर्तन्ते, येषां वस्तुतः आङ्ग्लानुवादः इति न कर्तुं शक्यते इति भवता एवं प्रतिपादितं वर्तते। आङ्ग्लानुवादकेभ्यः अथ आङ्ग्लभाषिभ्यः भावत्कः कः सन्देशः एतस्मिन् प्रसङ्गे? The non-translatable word will protect us from losing our culture, because जो translate हो गया word, that word is useless because you replace it. You don't need to say pran anymore, you can say breath. You don't need to say agni, you can say fire. So you agni becomes useless. It is no use, it is the same word. This way we are losing our vocabulary. By saying that this is not translatable, we preserve that word. We do not let it go because there is no English word like that. Second reason is, by introducing these Sanskrit words into the English language, my strategy is Sanskritization of English. I want to Sanskritize English. So I am saying let people speak English. Some people will speak Sanskrit, very few, but most people will speak English, at least for the next generation. I want to introduce Sanskrit words for them, make Sanskrit vocabulary part of the English language, not translatable. And this is what I am calling Sanskritization of English. This is very original idea. भवान् संस्कृतानुरागी,
वस्तुतः तत्रापि विशेषतः संस्कृतोपकारी न परं संस्कृतभाषी इति वर्तते भवन्तम् उद्दिश्य संस्कृतपारम्परिकाणां विदुषां कश्चन बृहान् आक्षेपः। कथमिव पश्यति भवान् ईदृशीम् आक्षेपस्थितिम्? It is true, I am not a Sanskrit speaker, and I am very happy that many other people are Sanskrit speakers. We need good Sanskrit speakers. My Swadharm is my Swadharm, somebody else has got a different focus. जो हमारा काम है उसके लिए I have to read thousands of pages of very serious English work, very serious English language, scholarship, philosophy, history, all kind of things. I have to understand Marx and Freud and postmodernism, post-colonial studies. I have to understand all that. And I do understand that. संस्कृतं भारतीय संस्कृतिं च समाश्रित्य शेल्डन् पोलॉक, वेंडी डोनिगर सदृशैः पाश्चात्य बुद्धिजीविभिः अथ देवदत्त पटनायकादि भारतीय वक्तृभिः विहितानाम् उद्धृत तथ्यानां समालोचनाक्रमे भवता संस्कृतस्य प्रथितोपस्थापन रीतिमनुसृत्य पूर्वपक्षः, उत्तरपक्षः, ततश्च सिद्धान्तपक्षः अथवा निर्णयः इति विषद्यते। अस्मद्दर्शकेभ्यः एकम् उदाहरणं, कमप्येकम् उदाहरणं प्रदर्श्य सिद्धान्तपक्षस्य स्वरूपं कृपया स्पष्टयतु। One example is Wendy Doniger looks at Lingam and looks at Sri Ramakrishna and Vivekanand and Krishna, and she finds sex everywhere. When in one place when Ramakrishna tells Vivekanand, please come sit on my lap, so she says it is a homosexual. He is having homosexual affair. So she is looking at it from Freudian Siddhant. It is not what our view is. She does not understand our culture. ये उनके विचार है. So ये इसीलिए इसी प्रकार से हम बहुत डिटेल में पूर्व पक्ष उत्तर पक्ष करते हैं. ईदृशानां पूर्वपक्षाणाम् अथ भवदीयोत्तरपक्ष समन्वितानां सिद्धान्तानां संदर्भे द लैंग्वेज ऑफ द गॉड्स इन द वर्ल्ड ऑफ मेन इत्येतादृशानां पुस्तकानां किं भूतं स्थानम्? शेल्डन पॉलॉक की जो पुस्तक है लैंग्वेज ऑफ द गॉड्स इन द वर्ल्ड ऑफ मेन, फर्स्ट पार्ट संस्कृत इज देव भाषा, बिल्कुल ठीक बोला, करेक्ट. बट देन ही सेज आफ्टर फ्यू पेजेस ही सेज इट एंटर्ड द वर्ल्ड ऑफ मेन, व्यवहारिका. So he says the Paramarthika we should reject. Okay. But we don't reject. When the Deva Bhasha enters your life and my life, we don't reject the Deva Bhasha. It is still Deva Bhasha. But I use practical way. I use it for practical thing, but I don't forget the Deva Bhasha. It is still the language of the gods. While it becomes also in the world of men. It is not one or the other, it is both together. So when he says it's now Sanskrit is the world of men, so what he means by that? He means it has to be used by leftist social scientists. It is a way to, you read Shastra to find out where they are discriminating, why, what is the hidden meaning, how Ram is exploiting Sita. This is the kind of vichar in this book. भवेन्नाम ब्रिटिश पार्लियामेंट रूपं प्रथितस्थलं USA UK इति तत्रस्थं बौद्धिकं पटलम् उत भारतीय चिन्तकवर्गसम्बद्धः भारतीयः वैश्विकः वा मञ्चविशेषः सर्वत्रैव भवतः धर्मयोद्धृरूपेण कीर्तिः वर्तते. परं भारतीय संस्कृतिसमुन्नायकेन भवता तत्र तत्र कीदृश्यः प्रतिक्रियाः अवाप्ताः? ठीक है, दिस इज वेरी गुड. ब्रिटिश पार्लियामेंट में हमने दो घंटे का हमारा प्रोग्राम हुआ था. उन्होंने हमको इनवाइट किया था. उसमें कंजर्वेटिव एमपीज भी और लिबरल एमपीज भी, दोनों पार्टीज के एमपीज आए थे. तो उन्होंने काफ़ी प्रशंसा की कि ये जो हमने आइडियाज़ दिए हैं, ये आइडियाज़ ऐसे ओरिजिनल आइडियाज़ हैं. आई हैव ट्राइड टू रिप्रेजेंट भारतीय संस्कृति वर्ल्ड वाइड, और मैं चाहता हूँ कि हमारे लोग हमको सहायता दें. एंड आई वॉन्ट टू से दिस वंस. If I were a Chinese person doing it for China, the whole government would be helping me. If I were an Arabic person, the king of Saudi Arabia would give me lot of money कि अरे वाह क्या कर दिया आपने. Any other civilization, a person like me doing this work for 25 years would be considered very important and they would help him. So here I am doing this on my own. I will continue doing this on my own because this is my Swadharma. श्रीमन् एवं सुबद्धं तथ्यान्वितं च भवदीय प्रतिपादनं नूनम् आह्लादकरं प्रातीयत इति आकलय्य भवत्कृते अर्पयामि प्रभुतं धन्यवादम्. धन्यवाद.
संस्कृतोपासनं हि सर्वैरेव अनुकरणीयं। तदर्थञ्च सहाय्यी भवति अस्मदीयः संस्कृतशिक्षणक्रमः खेलक्रमे संस्कृतशिक्षणम्। नमस्कारः। अद्य पुनः संस्कृतशिक्षणाय वार्तावल्याः कक्षायां भवतीनां च हार्दं स्वागतं। पूर्वकक्षायां वयं कथामाध्यमेन संस्कृतवाक्यानाम् अभ्यासं कृतवन्तः। अद्य पुनः कथामाध्यमेनैव संस्कृतवाक्यानाम् अभ्यासं करिष्यामः। एकस्मिन् वने एकः वटवृक्षः आसीत्। तस्मिन् वटवृक्षे एकः काकः एका काकी द्वौ एव तत्र वसतः स्म। तस्य वृक्षस्य कोटरे एकः कृष्णसर्पः अपि आसीत्। सः कृष्णसर्पः तयोः शावकान् खादति स्म। द्वौ एव तत्र चिन्ताग्रस्तो अभवताम्। काका अवदत्, भो कष्टं, कृष्णसर्पः आवयो शावकान् खादति। काकी अवदत्, भो आवयो मित्रं शृगालः अस्ति, चलतु शृगालस्य पार्श्वे गच्छावः। शृगालस्य पार्श्वे गत्वा द्वौ एव वदतः, भो मित्र शृगाल, एकः कृष्णसर्पः आवयो शावकान् खादति। शृगालः वदति, भो मित्र चिन्ता मास्तु, कस्यचित् राज्ञः राजभवने गच्छतु, ततः कनकसूत्रम् आदाय कृष्णसर्पस्य कोटरे स्थापयतु। शृगालस्य वचनं श्रुत्वा द्वौ एव राजभवनं प्रति अगच्छताम्। राजभवने राजा स्नानम् आचरति स्म। राजा स्वकीयं वस्त्रं, स्वकीयम् आभरणं, स्वकीयं कनकसूत्रं सरोवरस्य तटे स्थापयित्वा स्नानम् आचरति स्म। काकी सद्य एव गत्वा कनकसूत्रम् उत्थाप्य स्वकीयं नीडं प्रति, स्वकीयं वृक्षं प्रति गतवती। तत्र च कृष्णसर्पस्य कोटरे तं कनकसूत्रं स्थापितवती। राजपुरुषः तस्मिन् वृक्षे आरूढः अभवत्। तत्र कृष्णसर्पस्य कोटरे कनकसूत्रं दृष्टवान्, किन्तु तत्र कृष्णसर्पः फलं प्रसार्य तत्र आसीत्। तो तत्र राजपुरुषेण लगुडेन, अनेन लगुडेन तत्र कृष्णसर्पं सः मारितवान्। अथ च कनकसूत्रं गृहीत्वा सः राजभवनं प्रति गतवान्। काकः काकी च तत्र सुखेन वसतः स्म। अत एव उक्तं, यदा बलशाली शत्रुः भवति तदा बलेन किमपि न भवति, उपायेन भवति। केन भवति? उपायेन भवति। अत एव उक्तं, उपायेन जयो यादृक् रिपोस्तादृक् न हेतिभिः उपायज्ञोल्पकायोभिः न शूरः परिभूयते। अस्तु, साम्प्रतं सम्पन्नायं कक्षा आगामी सप्ताहे पुनः समागमिष्यामः। तावत्पर्यन्तं नमस्कारः। उपायः आवश्यकः, उपायः करणीयः खलु कार्यसफलतायै। किं भवती मां बोधयति? एवमेव जानातु, अङ्केऽस्मिन् अग्रे गमनाय उपायः योजनीयः। मास्तु संशयः। अत्र सज्जोऽस्मि परिधिप्रभागमादाय। तत्र च स्वीयाभिनयप्रतिभया खलु पुरुषोऽप्येकः अमरताङ्गतः। केवलं खलपुरुषत्वेन ख्यातः उत वा चतुरस्रम् अभिनयकलया? एवमपि जानातु, स चास्ति मर्मभेदीश्वरमण्डितः अमजद खानः। पुत्र अचिराद् विधेहि शयनम्, अन्यथा नूनम् आयास्यति गब्बरसिंहः। इदमस्ति शोले इति चलचित्रानुगतेषु लोकप्रसिद्धकथनेषु एकतमम् अमजद खान परिचायकं तदीय प्रसिद्धचरित्रनिरूपकं च वचनम्।
शोले यदापि अस्य चलचित्रस्य विषये वार्ता श्रूयते सर्वप्रथमं मनः पटले आविर्भवति स्मृतिः गब्बर सिंहस्य उत वा अमजद खानस्य। जो डर गया समझो मर गया। हिंदी चलचित्र जगतः सोऽयं खलनायकः यो हि एनामेव भूमिकाम् अवलम्ब्य इतिहास गाथासु अमर पदवीम् अधिरूढः। मुंबई चलचित्र विश्वे यदा यदापि खल भूमिकानां चर्चा भविष्यति अमजद खानस्य नाम नूनं मूर्धन्यम् आविर्भविष्यति। गतशताब्दे 40 वत्सरे नवंबर मासिके 12 अहनि पेशावरे लब्धजन्मनः अमजद खानस्य पिता जयन्तः लोकविश्रुतः अभिनेता आसीत्। गतशताब्दीये सप्तमे दशाब्दे रमेश सिप्पी इत्यस्य ख्यातनाम्नो निर्देशकस्य शोले इति चलचित्रं निर्माणाधीनम् आसीत्। तस्मिन् गब्बर सिंहस्य खलभूमिकायै असौ डैनी इत्येनं प्राधान्येन कामयते स्म। तथापि तस्य समयाभावकारणात् चलचित्रलेखकेन सलीम खानेन अस्यै भूमिकायै अमजदस्य नाम संस्तुतम्। एवञ्च अमजदः गब्बर सिंह भूमिकाम् अधिगतवान्। बहुत यारा न लगता है। शोले चलचित्रे संस्मरणीयाभिनयानन्तरम् अमजद खानः अकस्मादेव नाना चलचित्र भूमिकाः अवाप्तवान्। तत्र च तदीयाभिनय प्रतिभा चन्द्रकलेव उत्तरोत्तरं तेजस्विताम् आपद्यत। हम कहते हैं रुक जाओ, कौन हो तुम? साहब हम हरियाणवी होते हैं, लड़ाई झगड़े से कोई फायदा नहीं है। आप इन लुड़का लुड़की की हथकड़ियां खोलना चाहते हैं ना, हम खोल देते हैं, चाबी हमारे पास है। महानायकेन अमिताभ बच्चनेन सह अमजदेन विविध चलचित्रेषु अभिनीतम्। मुकद्दर का सिकंदर, लावारिस, नसीब, याराना इत्यादीनि सकलानि अपि चलचित्राणि अतिशय लोकप्रियतां गतानि। एषु च अमजदस्य प्रभावकाभिनयेन प्रमाणितं यदसौ सर्वविध भावाभिव्यक्तये समर्थोऽस्ति। खलभूमिका उत वा गंभीर भूमिका अथवा हास्याभिनयो वा सर्वत्रैव अमजदस्य अभिनय मुद्रा अनन्या अवर्तत। जी हाँ। शतरंज के खिलाड़ी, कुर्बानी, हीरालाल पन्नालाल समेतेषु शताधिक चलचित्रेषु अमजदेन अभिनीतम्। दर्शकानां च स्नेहानुरागः समधिगतः। नास्ति एषः समर्थाभिनयपटुः अमजद खानः अद्य देही रूपेण अत्र। बैड। मेरा नाम इंस्पेक्टर खान है, मैं कुछ सवाल पूछने आया हूँ। ये कोई सवाल पूछने का वक्त नहीं है इंस्पेक्टर। शट अप! जब मैं तुमसे सवाल पूछूंगा जवाब तुम दोगे। फिलहाल मैं इससे सवाल पूछ रहा हूँ, जवाब यही देगा। अंडरस्टैंड? तथापि तदभिनीताः भूमिकास्तु निस्संशयं चिराय राजिष्यन्ते आस्माकीनेषु स्मृतिकुंजेषु। दो हाथों की देखो शान, ये अल्लाह है ये भगवान, यारी मेरी कहती है यार पे कर दे सब कुर्बान। कुर्बानी कुर्बानी कुर्बानी, अल्लाह को प्यारी है कुर्बानी। यद्यपि महान् एषः खलनायकः अस्माकं समक्षं नास्ति, तथापि स्वीयैः प्रसिद्धाभिनयकलापाटवैः स्मृतिविग्रहवान् वर्तिष्यते। कुर्बानी कुर्बानी कुर्बानी, अल्लाह को प्यारी है कुर्बानी। कुर्बानी कुर्बानी कुर्बानी, अल्लाह को प्यारी है कुर्बानी। भो गवीश, किमस्ति अधुना प्रस्तोतव्यम्? किमेतत् ज्योतिः विस्मृतवती भवति सर्वं। विगताङ्के अस्माभिः आस्माकीनस्पर्धागीतस्य निर्णयस्तु घोषितः, परन्तु नैव घोषितमासीत् नूतनस्पर्धागीतम्। आम्, स्मरामि गवीश। तदानीं न घोषितमासीत्, परम् अद्य तु घोषणीयं तदत्र। सूचयतु भवानेव। अयि दर्शकाः, न इतः परं वितनोमि भवताम् औत्सुक्यम्। इदमस्ति अभिनवं स्पर्धागीतम्। किसके सासों की सरगम, और इस दिन
सगद्गदं पितृस्मरणकारी लता मंगेशकर स्वरालंकृतं च गीतमिदं यथा नियमम् अनूद्य भवद्भिः एप्रिल मासे 30 दिनं यावत् अस्मभ्यं प्रेषणीयम्। इन्दीवर विरचितस्य च अस्य गीतस्य स्पर्धा निर्णयः मे मासे 5मे दिने ज्ञापयिष्यते। इदानीं च सम्प्राप्ताः वयं वार्तावल्याः अस्य अङ्कस्य अन्तिमे समापन पदक्रमे। ग्रीष्मर्तौ सम्प्रति अनुदिनम् ऊष्मा प्रभावः प्रवर्धते। अस्मिन् च स्थितौ संरक्षिताः स्वस्थाः भवन्तु सर्वे तत्र भवन्तः। अनुज्ञापयन्तु च अस्मान् आगामि सप्ताहे पुनरागमनाय। नमो नमः। मधुरं मधुरमो मधुरे मधुपवने मधुरं मधुरमो मधुरे मधुपवने शोभनं भणसि भूयः धावसि सखी धृमिथ शोभनं भणसि भूयः धावसि सखी धृमिथ करोषि नर्तनं सलिला मधुरो मधुमाशोऽयम् ढोलकसमितं ओये सखे पेपाभिचयुतं ओये सखे ढोलकसमितं ओये सखे पेपाभिचयुतं ओये सखे गगनसमितं मनस्ते चलितं ओये सखे गगनं पुरीतं रागै भुवनं भूयुपि भावै मोहनं बिहुगानमिदम् मोहनं बिहुगानमिदम्